श्रीमद् वाल्मीकीय रामायण द्वितीयोध्याय। नारद सनत कुमार संवाद। सुदासिया सोमदत्त नामक ब्राह्मण को राक्षसत्व की प्राप्ति तथा रामायण कथा श्रवण द्वारा उससे उद्धार। मूल पाठ। ऋषय ऊचु कथं सनत कुमाराय देवर्षिर्नारदो मुनिः प्रोक्तवान् सकलान् धर्मान् कथं तौ मिलिता विभौ कस्मिन् क्षेत्रे स्थितो तात तावुभौ ब्रह्मवादिनौ यदुक्तं नारदेनास्मि ततत्वं ब्रूहि महामुने। सूत उवाच सनकाद्या महात्मानो ब्रह्मणस्तनया स्मृताः निर्ममा निरहंकाराः सर्वे ते ह्यूर्ध्वरेतस तेषां नामानि वक्ष्यामि सनकश्च सनन्दनः सनत्कुमारश्च तथा सनातन इति स्मृतः। विष्णुभक्ता महात्मानो ब्रह्मध्यानपरायणाः सहस्रसूर्यसङ्काशाः सत्यवन्तो मुमुक्षवः एकदा ब्रह्मणः पुत्राः सनकाद्या महोजसः मेरुशृङ्गे समाजग्मुर्वीक्षितुं ब्रह्मणः सभाम् तत्र गंगा महापुण्यां विष्णुपादोद्भवां नदीं निरीक्ष्य स्नातुमुद्युक्ताः सीताख्यां प्रथितोजसः। एतस्मिन्नन्तरे विप्रा देवर्षिर्नारदो मुनिः आजगामोच्चरन्नाम हरिर्नारायणादिकम् नारायणाच्युतानन्त वासुदेव जनार्दन यज्ञेश यज्ञपुरुष राम विष्णु नमोस्तुते इत्युच्चरन् हरिर्नाम पावयन्नखिलं जगत् आजगामस्तुवन् गंगा मुनिलोकैकपावनी। अथायान्तं समुद्वीक्ष्य सनकाद्या महोजसः यथार्हमरणं चक्रुर्वन्दे सोपितान् मुनीन्। अथ तत्र सभामध्ये नारायणपरायणं सनत्कुमारः प्रोवाच नारदं मुनिपुङ्गवम्। सनत्कुमार उवाच सर्वज्ञोऽसि महाप्राज्ञो मुनिशानां च नारद हरिभक्तिपरो यस्मात् त्वत्तो नास्त्यपरोऽधिकः येनेदमखिलं जातं जगदस्थावरजङ्गमं गङ्गापादोद्भवा यस्य कथं स ज्ञायते हरिः अनुग्राहोऽस्मि यदि ते तत्वत्तो वक्तुमर्हसि। नारद उवाच नमः पराय देवाय परात् परतराय च परात् परनिवासाय सगुणाय गुणाय च ज्ञानज्ञानस्वरूपाय धर्माधर्मस्वरूपिणे विद्याविद्यास्वरूपाय स्वस्वरूपाय ते नमः। ये दैत्यहन्ता नरकान्तकश्च भुजाग्रमात्रेण च धर्मगोप्ता भूभारसङ्गातविनोदकामम् नमामि देवं रघुवंशदीपम्। आविर्भूतश्चतुर्धायः कपिभिः परिवारितः
हतवान् राक्षसानीकं रामं दाशरथिं भजे। एवमादिन्येकानि चरितानि महात्मनः तेषां नामानि संख्यातुं शक्यन्ते नाब्धकोटिभिः। महिमानं तु यन्नाम्नः पारं गन्तुं न शक्यते। मुनिभिश्च मुनीन्द्रैश्च कथं तं क्षुल्लको भजेत्। यन्नाम्नः स्मरणेनापि महापातकिनोऽपि ये पावनत्वं प्रपद्यन्ते कथं स्तोष्यामि क्षुल्लधिः। रामायणपराये तु घोरे कलियुगे द्विजा त एव कृतकृत्याश्च तेषां नित्यं नमोऽस्तु ते। ऊर्जे मासीशिते पक्षे चैत्रे माघे तथैव च नवान्ना किल श्रोतव्यं रामायण कथामृतम्। गौतमः शापतः प्राप्तः सुदाशो राक्षसीं तनुं रामायण प्रभावेण विमुक्तिं प्राप्तवानसौ। सनत्कुमार उवाच रामायणं केन प्रोक्तं सर्वधर्मफलप्रदं प्राप्तः कथं गौतमेन सोदाशो मुनिसत्ततम्। रामायण प्रभावेण कथं भूयो विमोक्षितः अनुग्राहोऽस्मि यदि ते तत्त्वतो वक्तुमर्हसि सर्वमेतद्दशेषेण मुनेनो वक्तुमर्हसि। शृण्वतां वदतां चैव तथा पापविनाशिनी। नारद उवाच शृणु रामायणं विप्र यद्वाल्मीकिमुखोद्गतं नवान्ना खलु श्रोतव्यं रामायण कथामृतम्। आस्ते कृतयुगे विप्रो धर्म कर्म विशारदः सोमदत्त इति ख्यातो नाम्ना धर्मपरायणः। विप्रस्तु गौतमाख्येन मुनिना ब्रह्मवादिना श्रावितः सर्वधर्माश्च गंगातीरे मनोरमे। पुराणशास्त्रकथनैस्तेनाशो बोधितोऽपि च श्रुतवान् सर्वधर्मान् वै येनोक्तान् अखिलानपि। कदाचित् परमेशस्य परिचयापरोऽभवत् उपस्थितायापि तस्मै प्रणामं न चकार सः। स तु शान्तो महाबुद्धिर्गौतमस्तेजसां निधिः। शास्त्रोदितानि कर्माणि करोति स मुदं ययो। यत्वर्चितो महादेव शिव सर्वजगद्गुरु। गुरुर्व्याकृतं पापं राक्षसत्वे नियुक्तवान्। उवाच प्राञ्जलिर्भूत्वा विनयेषु च कोविदः। विप्र उवाच भगवान् सर्वधर्मज्ञ सर्वदर्शिन सुरेश्वर क्षमस्व भगवन् सर्वमपराध कृतो मया। गौतम उवाच ऊर्जे माशेषिते पक्षे रामायण कथामृतं नवान्ना चैव श्रोतव्यं भक्तिभावेन शारदम्। नात्यन्तिकं भवेतेतत् द्वादशाब्दं भविष्यति। विप्र उवाच येन रामायणं प्रोक्तं चरितानि तु कस्य वै। एतत् सर्वं महाप्राज्ञ संक्षेपाद् वक्तुमर्हसि। मनसा प्रीतिमापन्नो ववन्दे चरणौ गुरो। गौतम उवाच शृणु रामायणं विप्र वाल्मीकि मुनिना कृतं। येन रामावतारेण
राक्षसा रावणादयः। हतास्तु देवकार्यं हि चरितं तस्य तच्छृणु। कार्तिके च शिते पक्षे कथा रामायणस्य तु। नवमे अन्निशोतव्या सर्वपापप्रणाशिनी। इत्युक्त्वा चार्थसम्पन्नो गौतमः स्वमाश्रमं ययौ। विप्रोऽपि दुःखमापन्नो राक्षसीं तनुमाश्रितः। शतपीडितः पिपासार्तो नित्यं क्रोधपरायणः। कृष्णाक्षपाद्युतिर्भीमो बभ्रामा विजने वने। मृगाश्च विविधास्तत्र मनुष्याश्च सरीसृपान्। विहगान् प्लवङ्गाश्चैव वृषभात्तान् भक्षयन्। अस्थिभिर्बहुभिर्विप्राः वीतरक्तकलेवरैः। रक्तादप्रेतकश्चैव येनाशीदभूर्भयङ्करी। ऋतुत्रिये सपृथिवीं शतयोजनविस्तारां। कृत्वातिदुःखितां पश्चाद्वनान्तरमागत पुनः। तत्रापि कृतवान् नित्यं नरमांसासनं तदा। जगाम नर्मदातीरे सर्वलोकभयङ्करः। एतस्मिन्नन्तरे प्राप्त कश्चित् विप्रो अतिधार्मिकः। कलिङ्गदेशसम्भूतो नाम्ना गर्ग इति स्मृतः। वहन् गङ्गाजलं स्कन्धे स्तुवन् विश्वेश्वरं प्रभुं। गायन्नामानि रामस्य समायातो अतिहर्षितः। तमायान्तं मुनिं दृष्ट्वा सुदाशो नाम राक्षसः। प्राप्तो नः कारणेत्युक्त्वा भुजावुद्यम्य तं ययो। येन कीर्तितनामानि श्रुत्वा दूरे व्यवस्थितः। अशक्तं द्विजं हन्तुम् इदमूचे स राक्षसः। राक्षस उवाच अहो भद्रमहाभाग नवस्तुभ्यं महामुने। नाम स्मरणमात्रेण राक्षसा अपि दूरगाः। मया प्रभक्षिता पूर्वं विप्रा कोटिसहस्रशः। नाम प्रावरणं विप्र रक्षति त्वां महाभयात्। नाम स्मरणमात्रेण राक्षसा अपि सो वयं। परां शान्तिं समापन्ना महिमा कोच्युतस्य हि। सर्वथा त्वं महाभाग रागातिरहितो द्विज। रामकथा प्रभावेण वायुस्मात्पातकाधमा। गुरुर्वज्ञा मया पूर्वं कृता च मुनिसत्ततं। कृतश्चानुग्रह पश्चात् गुरुणोक्तमिदं वचः। वाल्मीकि मुनिना पूर्वं तथा रामायणस्य च। ऊर्जे मासे शिते पक्षे श्रोतव्या च प्रयत्नतः। गुरुणामपि पुनः प्रोक्तं रम्यं तु शुभदं वचः। नवान्ना खलु श्रोतव्यं रामायणकथामृतम्। तस्माद् ब्रह्मन् महाभाग सर्वशास्त्रार्थकोविद। कथाश्रवणमात्रेण वाह्यस्मात् पापकर्मणः। नारद उवाच ततो रामायणं ख्यातं राममाहात्म्यमुत्तमं। निशम्य विस्मयाविष्टो बभूव द्विजसत्तमः। ततो विप्रकृपावृष्टो रामनामपरायणः।
सुदासराक्षसं नाम चेतं वाक्यमथाब्रवीत्। विप्र उवाच राक्षसेन्द्रमहाभागा मतिस्ते विमलाभवत्। अस्मिन्नूर्जेसिते पक्षे रामायणकथां शृणु। शृणु त्वं राममाहात्म्यं रामायणभक्तिपरायणः। रामध्यानपराणां च कः समर्थ प्रबाधितुम्। रामभक्तिपरो यत्र तत्र ब्रह्मा हरिः शिवः। तत्र देवाश्च सिद्धाश्च रामायणपराः नराः। तस्मादुर्जेशिते पक्षे रामायणकथां शृणु। नवान्ना खलु श्रोतव्यं सावधानः सदा भव। इत्युक्त्वा कथयामास रामायणकथां मुनिः। कथाश्रवणमात्रेण राक्षसत्वमपाकृतं। विसृज्यं राक्षसं भावं भवद्देवतोपमः। कोटिसूर्यप्रतीकासु नारायणसमप्रभा। शङ्खचक्रगदापाणिर्हरे षद्मः जगामस। स्तुवन तं ब्रह्मणं सम्यक् जगाम हरिमिन्दिरम्। नारद उवाच तस्मात् शृणुध्वं विप्रेन्द्र रामायणकथामृतम्। स तस्य महिमा तत्र ऊर्जिमासि च कीर्त्यते। यन्नाम स्मरणादेव महापातककोटिभिः। विमुक्तः सर्वपापेभ्यो नरो याति परां गतिम्। रामायणेति यन्नाम सकृदप्युच्यते यदा। तदेव पापविनिर्मुक्तो विष्णुलोकं स गच्छति। ये पठन्ति सदाख्यानं भक्त्या शृण्वन्ति ये नरा। गङ्गास्नानाच्छदगुणं तेषां सञ्जायते।